सम्भाषणसन्देशः फेब्रुवरी 2018 मासस्य मासपत्रिका बालमोदिनी श्रेष्ठानि तत्त्वानि। कथाकारः गुरुमूर्तिः। कदाचित् कश्चन पण्डितः नद्यां स्नानं कुर्वन् मातुः प्रीतिः परा लोके बलं भ्रातुः परं मतं किरणा हि परं ज्योतिः परं गङ्गोदकं ध्रुवम् इति श्लोकम् उच्चारितवान्। तदवसरे वस्त्रक्षालनाय तत्र आगता कदाचित् महिला एतं श्लोकं श्रुत्वा हसितवती। एतत् अपमानाय मन्यमानः सः पण्डितः ग्राममुख्यं दृष्ट्वा दोषारोपणम् अकरोत्। ग्राममुख्यः तां महिलाम् आनाय्य अपृच्छत्, त्वया पण्डितस्य अपमाननं किमर्थं कृतम् इति। तदा सा महिला अवदत्, मया पण्डितवरस्य अपमाननं न कृतं कदाचिदपि इति। अद्य स्नानसमये मया उच्यमानं श्लोकं श्रुत्वा उपेक्षया हसन्त्या त्वया किं मम अपमाननं न कृतं? पण्डितः क्रोधेन अपृच्छत्। तत्र भवता उच्यमानं श्लोकं श्रुत्वा मया हसितम् इति तु सत्यं, यतः तस्य श्लोकस्य आशयः हासजनकः एव आसीत्। महिला वदत्, किं मातुः प्रीतिः श्रेष्ठा न? किं भ्राता बलकारी न? किं सूर्यकिरणाः ज्योतिरूपाः न? किं गङ्गाजलं पवित्रं न? इति अपृच्छत् पण्डितः। भवदुक्तानां श्रेष्ठता स्यात् कदाचित्, किन्तु ततोपि श्रेष्ठानि तत्त्वानि अन्यानि सन्ति लोके। यदि पितापुत्रयोः कलहः स्यात् तर्हि पुत्रपक्षं समर्थयति न माता, अपि तु पत्नी एव। अतः पत्न्याः प्रीतिः परालोके। यदा शत्रवः अस्मान् आक्राम्येयुः तदा तत्र बलायते बाहुः एव। अतः बलं बाह्वोः परं मतम्। यदि नेत्रे न स्यातां तर्हि जीवनमेव अन्धकारमयं स्यात्। अतः मया उच्यते दृष्टिशक्तिः परं ज्योतिः इति। यदि वृष्टिः स्यात् तर्हि एव जनानां जीवनं प्रचलेत्। अतः परं मेघोदकं ध्रुवम् इति वचनस्य एव औचित्यम् इति विवृतवती सा महिला। तस्याः कथनं श्रुत्वा तत्रत्याः सर्वे सम्मतिपूर्वकं शिरः चालितवन्तः। कथा समाप्ता।